कार्पण्य पंचिकास्तोत्रम ध्यानः कोणे नाच्नोः पृथुरुचिः मितो हारिणा लिह्यमाना वेकैकेन प्रचुरपुलकेनोपगुडौ भुजेन गौरी श्यामो वसनयुगलं श्यामगौरं वसानौ राधाकृष्णौ स्मरविलिसोद्यामृतुष्णौ स्मरामि अथ श्रीकार्पण्य पंचिकास्तोत्रम श्रीवृन्दावनेशौ जयतः तिष्ठन् वृन्दाटवीकुञ्जे विज्ञप्तिं विददत्यसौ वृन्दाटवीशयोः पादपद्मेषु कृपणो जनः नवेन्दीवरसन्दोहसौन्दर्या स्कन्दनप्रभं चारुगोरोचना गर्वगौरभग्रासि गौरभां शातकुम्भकदम्बश्रीविडम्बि स्फुरदम्बरं हस्ता किशुङ्कस्यांशून् अशुङ्केन विराजितं सर्वकैशोरहृद्वन्दचूडारूढ हरिन्मणिं गोष्ठाशेषा किशोरिणीं तम्मिलोत्तंसमल्लिकां श्रीश मुख्यात्मरूपणां रूपातिशयविग्रहं रमोज्ज्वलव्रजवधूव्रज विस्मापि सौष्ठवां सौरभ्यहतगान्धर्व गन्धोन्मादितमाधवं राधारोदनवंशीकमहती मोहिताच्युतां राधाधृतिधनस्तेन लोचनाज्वलचापलं दृग्ज्वल कलाभृङ्गीदष्टकृष्ण यदाम्बुजां राधागूढपरिहासप्रौढि निर्वचनीकृतं व्रजेन्द्रसुतनर्मोक्तिरोमाञ्चिततनूलतां दिव्यसद्गुणमाणिक्यश्रेणीरोहणपर्वतम् उमादि रमणीव्यूह स्पृहणीयगुणोत्करां त्वां च बृन्दावनाधीश त्वां च बृन्दावनेश्वरी काकुर्बिबन्धमानो तं मन्दं प्रारुतयते जनः दशभिः कुलकं योग्यतामेन काचिद्वां कृपालाभाय यद्यपि महाकृपालु मौलित्वात् तथापि कुरुतं कृपान् अयोग्ये सापराधेऽपि दृश्यन्ते कृपयाकुलाः महाकृपालवो हन्तलोके लोकेशवन्दितो भक्तेर्वा करुणाहेतोर्लेशाभासोऽपि नास्ति मे महालीले शरतया तदप्यत्र प्रसीदतं जने दुष्टेऽप्यभक्तेऽपि प्रसीदन्तो विलोकिताः महालीला महेशाश्च हा नाथो बहवो भुवि अधमोऽप्युत्तमं मत्वा स्वममज्ञेऽपि मनीषिणं शिष्टं दुष्टोऽप्ययं जन्तुर्मन्तं व्यदित यद्यपि तथाप्यस्मिन् कदाचित् वामदीशो नाम ज्वल्पिनि अवध्यवृन्दनिस्तारिनामभासौ प्रसीदतं यदक्षभ्यं नु युवयोः सकृद्भक्तिलवादपि तदागः क्वापि नास्त्येव कृताशां पार्थये ततः हन्त क्लीबोऽपि जीवेयं नीतः कष्टेन दृष्टतां मुहुः प्रार्थयते नाथो प्रसाद कोऽप्युदञ्चतु एष पापी रुदन् उच्चैरादाय रदनैस्तृणं हा नाथो नाथेति प्राणी सीदत्यत्र प्रसीदतं हा हा रावमसौ कुर्वन् दुर्भगो भिक्षते जनः एतां मे शृणुतुं काकुं काकुं शृणुतमीश्वरौ याचे फुत्कृत्य हा हा काकुभिराकुलः प्रसीदतमयोग्येऽपि जनेऽस्मिन् करुणार्णवौ क्रोशत्यार्थस्वरैरास्ये न्यस्याङ्गुष्ठमसौ जनः कुरुतं नातौ करुणाकनिकामपि वाचेह दीनया याचे साक्रन्द मतिमन्ददीः किरतं करुणस्वान्तौ करुणोर्मिच्छट्टमापि मधुराः सन्ति यावन्तो भावाः सर्वत्र चेतसा तेभ्योऽपि प्रेममधुरं प्रसीदीकुरुतं निजं सेवा मे बाध्यवां देवा विहे किञ्चन नापरं प्रसादाभिमुखौ हन्त भवन्तौ भवतां मयि नातितं परमेवद मनाथजनवत्सलौ स्वं साक्षात् दास्यमेवास्मिन् प्रसादीकुरुतं जने अञ्जलिं मूर्तिं विन्यस्य दीनोऽयं भिक्षते जनः अस्य सिद्धिरभीष्टस्य सुकृदप्यपपाद्यताम् अमलो वां पारिमलः कदा परिमलन् वने अनर्घेन प्रमोदेन ज्ञानं मे गूर्णयिष्यति रञ्जयिष्यति कर्णो मे हंसगुञ्जितगञ्जनं मञ्जुलिं किं
नु युवयोर्मञ्जरीकलसिञ्जितं सौभाग्य अङ्कारताङ्गिलदक्षितानि पदानि वां कदा वृन्दावने पश्यन् उन्मदिष्यत्ययं जनः सर्वसौन्दर्यमर्यादानि राज्यपदनीरजौ किमपूर्वाणि पूर्वाणि हा ममाश्नोर्विदास्यत शुचिराशफला भोगपदाम्बोजविलोकनौ युवां साक्षाञ्जनास्यस्य भवेतामिह किं भवे कदा वृन्दाटवीकुञ्जकन्दरे सुन्दरोदयौ केलन्तौ वां विलोकिष्ये सुरतौ नातिदूरतः गुर्वाय तत्तया क्वापि दुर्लभान्योन्यवीक्षणौ मितः सन्देशसीदुभ्यां नन्दयिष्यामि मां कदा गवेषयन्तावन्योऽयं कदा वृन्दावनान्तरे सङ्गमस्य युवां लप्स्ये हरिणं पारितोषिकं पनीकृत मितोहारलञ्छनव्यग्रहस्तयोः कलिं द्यूते विलोकिष्ये कदा वां जितकाशिनोः कुञ्जे कुसुमशय्यायां कदा वामर्पिताङ्गयोः पादसंवाहनं हन्तं जनूयं रचयिष्यति कन्दर्पकलहोद्धुटत्रुटितानां लतागृहे कदा गुम्फामहाराणां भवन्तौ मां नियोक्षतः केलिकल्लोलविस्रस्तान् हन्त वृन्दावनेश्वरी कर्हि बर्हि तैर्वां मण्डयिष्यामि कुन्तलान् कन्दर्पकेलिपाण्डित्यखण्डिताकल्पयोरहं कदा वामलिकद्वन्द्वं करिष्ये तिलकोज्ज्वलम् देवारभ्ये वनस्रग्भिदृशौ ते देवी कञ्चलैः अयं जनः कदा कुञ्जमाण्डपे मण्डयिष्यति जाम्बूनदा भाताम्बुलिपार्नान्यवदलस्य वां वदनाम्बुजयोरेष निदास्यति जनः कदा क्वासौ दुष्कृतकर्माहं क्व वामभ्यर्थने नीदृशी किं वा कं वा न युवयोरुन्मादयति माधुरी यया वृन्दावने जन्तुरनर्हो येष वास्यते तयैव कृपया नाथौ सिद्धिं कुरुतमीप्सितं कार्पण्यपञ्जिकामेतं सदा वृन्दाटवीनटौ गिरैव जल्पतोऽप्यस्य जन्तोः सिद्ध्यति वाञ्छितम् इति श्रीरूपगोस्वामिविरचितस्तवमालायां श्रीकार्पण्यपञ्जिकास्तोत्रं समाप्तम्।